चूडामणीकृतविधर्वलये कृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। कारिकावल्यां पञ्चपञ्चाशत् पर्यन्तो भागः। उद्भूतस्पर्शवद्द्रव्यं गोचरः सोऽपि च त्वचः रूपाण्यचक्षुषो योग्यं रूपमत्रापि कारणम् द्रव्याध्यक्षे त्वचो योगे मनसा ज्ञानकारणम् मनोग्राह्यं सुखं दुःखमिच्छा द्वेषो मतिः कृतिः ज्ञानं यन्निर्विकल्पाख्यं तदतीन्द्रियमिष्यते महत्त्वं षड्विधे हेतुरिन्द्रियं करणं मतम् विषयेन्द्रियसम्बन्धो व्यापारः सोऽपि षड्विधः सोऽपि षड्विधः द्रव्यग्रहस्तु संयोगात् संयुक्तसमवायतः द्रव्येषु समवेतानां तथा तत्समवायतः तत्रापि समवेतानां शब्दस्य समवायतः तद्वृत्तीनां समवाय समवायेन तु ग्रहः समवेत समवायेन तु ग्रहः समवेत समवायेन तु ग्रहः समवेत समवायेन तु ग्रहः समवेत समवायेन तु ग्रहः तद्वृत्तीनां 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 समवेत समवायेन तु ग्रहः प्रत्यक्षं समवायस्य प्रत्यक्षं समवायस्य प्रत्यक्षं समवायस्य प्रत्यक्षं समवायस्य विशेषणतया भवेत् विशेषणतया भवेत् विशेषणतया भवेत् विशेषणतया भवेत् प्रत्यक्षं समवायस्य विशेषणतया भवेत् प्रत्यक्षं समवायस्य विशेषणतया भवेत् प्रत्यक्षं समवायस्य विशेषणतया भवेत् प्रत्यक्षं समवायस्य विशेषणतया भवेत् तद्वृत्तीनां समवेत समवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् तद्वृत्तीनां समवेत समवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् तद्वृत्तीनां समवेत समवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् तद्वृत्तीनां समवेत समवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् विशेषणतया तद्वत् विशेषणतया तद्वत् विशेषणतया तद्वत् विशेषणतया तद्वत् अभावानां ग्रहो भवेत् अभावानां ग्रहो भवेत् अभावानां ग्रहो भवेत् अभावानां ग्रहो भवेत् तद्वृत्ति विशेषणतया तद्वदभावानां ग्रहो भवेत् विशेषणतया तद्वद्भावान्
विशेषणतया तद्वदभावानां ग्रहो भवेत् विशेषणतया विशेषणतया तद्वदभावानां ग्रहो भवेत् विशेषणतया तद्वदभावानां ग्रहो भवेत् यदि स्यादुपलभ्येत यदि स्यादुपलभ्येत यदि स्यादुपलभ्येत यदि स्यादुपलभ्येत इत्येवं यत्र प्रसज्यते इत्येवं यत्र प्रसज्यते इत्येवं यत्र प्रसज्यते इत्येवं यत्र प्रसज्यते यदि स्यादुपलभ्येतेत्येवं यत्र प्रसज्यते यदि स्यादुपलभ्येत इत्येवं यत्र प्रसज्यते यदि स्यादुपलभ्येते इत्येवं यत्र प्रसज्यते यदि स्यादुपलभ्येते इत्येवं यत्र प्रसज्यते यदि स्यादुपलभ्येते इत्येवं यत्र प्रसज्यते तद्वृत्तीनां समवेतसमवायेन तु ग्रहः प्रत्यक्षसमवायस्य विशेषणतया भवेत् विशेषणतया तद्वदभावानां ग्रहो भवेत् यदि स्यादुपलभ्येतेत्येवं यत्र प्रसज्यते अलौकिकस्तु व्यापारः अलौकिकस्तु व्यापारः अलौकिकस्तु व्यापारः अलौकिकस्तु व्यापारः त्रिविधः परिकीर्तितः त्रिविधः परिकीर्तितः त्रिविधः परिकीर्तितः त्रिविधः त्रिविधः परिकीर्तितः अलौकिकस्तु व्यापारस्त्रिविधः सम्प्रकीर्तितः अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञान सामान्यलक्षणो ज्ञान सामान्यलक्षणो ज्ञान सामान्यलक्षणो ज्ञान लक्षणो योगजस्तथा लक्षणो योगजस्तथा लक्षणो योगजस्तथा लक्षणो योगजस्तथा तद्वृत्तीनां तद्वदभावानां अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः तद्वृत्तीनां सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा आसक्तिराश्रयाणां तु आसक्तिराश्रयाणां तु आसक्तिराश्रयाणां तु
आसक्तिराश्रयाणाम् तु सामान्यज्ञानमिष्यते सामान्यज्ञानमिष्यते आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते आसक्तिराश्रयाणाम् तु सामान्यज्ञानमिष्यते आसक्तिराश्रयाणाम् तु सामान्यज्ञानमिष्यते आसक्तिराश्रयाणाम् तु सामान्यज्ञानमिष्यते। सही ना। तदिन्द्रियज तद्धर्म तदीन्द्रियज तद्धर्म तदिन्द्रियज तद्धर्म तदीन्द्रियज तदी नहीं तदिन्द्रियज तदीन्द्रियज तद्धर्म तदीन्द्रियज तद्धर्म तदीन्द्रियज तद्धर्म बोधसामग्र्यपेक्षते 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 बोधसामग्र्यपेक्षते। तदिन्द्रियज तद्धर्म भोगसामग्र्यपेक्षते तदीन्द्रिय तदिन्द्रियज तदीन्द्रियज तदीन्द्रियज तद्धर्म बोधसामग्र्यपेक्षते तदीन्द्रियज तद्धर्म बोधसामग्र्यपेक्षते तदीन्द्रियज तद्धर्म बोधसामग्र्यपेक्षते। विषयी यस्य तस्यैव विषयीयस्य तस्यैव विषयीयस्य तस्यैव विषयीयस्य तस्यैव व्यापारो ज्ञानलक्षणः व्यापारो ज्ञानलक्षणः व्यापारो ज्ञानलक्षणः व्यापारो ज्ञानलक्षणः विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः विषयीयस्य तस्यैव व्यापारो ज्ञानलक्षणः विषयीयस्य तस्यैव व्यापारो ज्ञानलक्षणः विषयीयस्य तस्यैव व्यापारो ज्ञानलक्षणः। योगजो द्विविधः प्रोक्तो योगजो द्विविधः प्रोक्तो योगजो द्विविधः प्रोक्तो योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः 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 युक्तयुञ्जानभेदतः। योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः योगजो द्विविधः प्रोक्तो द्विविधः प्रोधा महाप्रणय योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः विषयीयस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः
विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो। हाँ महाप्राण है, कितने बार बोलो मैं? द्विविधः प्रोक्तो भेदतः है, दो बार फिर ऐसे ही करते हैं गलती। योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदिन्द्रियज तद्धर्मभोग योगसामग्र्यपेक्षते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदिन्द्रियज तद्धर्मबोधसामग्र्यपेक्षते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदिन्द्रियज तद्धर्मबोधसामग्र्यपेक्षते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदीन्द्रियज तद्धर्मबोधः सामग्र्यपेक्षते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः तद्वृत्तीनां समवेतसमवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् विशेषणतया तद्वदभावानां ग्रहो भवेत् यदि स्यादुपलभ्येतेत्येवं यत्र प्रसज्यते अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदिन्द्रियज बोलो तदिन्द्रियज तद्धर्मबोधः सामग्र्यपेक्षते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः तद्वृत्तीनां समवेतसमवायेन तु ग्रहः प्रत्यक्षं समवायस्य विशेषणतया भवेत् विशेषणतया तद्वदभावानां ग्रहो भवेत् यदि स्यादुपलभ्येतेत्येवं यत्र प्रसज्यते अलौकिकस्तु व्यापारस्त्रिविधः परिकीर्तितः सामान्यलक्षणो ज्ञानलक्षणो योगजस्तथा आसक्तिराश्रयाणां तु सामान्यज्ञानमिष्यते तदीन्द्रियज तद्धर्मबोधः
बोधसामग्र्यपेक्ष्यते विषयी यस्य तस्यैव व्यापारो ज्ञानलक्षणः योगजो द्विविधः प्रोक्तो युक्तयुञ्जानभेदतः।